ओम श्री गणेशाय नमः। अथ श्री नारायण कवचम राजोवाच। यया गुप्तः सहस्राक्षः सवाहान् नृपसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्म नारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच। वृतः पुरोहितस्त्वाष्ट्रो महीन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु। विश्वरूप उवाच। धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वरम सन्नहेद्भय आगते पादयोर्जानुनोरूर्वो रुदरे हृद्यथोरसि। मुखे शिरस्यानुपूर्व्यां दोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद् द्वादशाक्षरविद्यया प्रणवादियकारान्त मङ्गुल्यङ्गुष्ठपर्वसु। न्यसेद्हृदय ओंकारं विकारमनुमूर्धनी सकारं तो भ्रुवोर्मध्ये णकारं शिखया दिशेत्। वेकारं नेत्रयोर्युञ्ज्यान् नकारं सर्वसन्धिषु। मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः। सविसर्गं फडन्तं तत सर्वदिक्षु विनिर्दिशेत्। ओम विष्णवे नमः। आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ओम हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चापां पाशां दधानोष्टगुणोष्टबाहुः। जलेषु मां रक्षतु मात्स्यमूर्तिर यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवामनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः। दुर्गेष्वटव्याज्यमुखादिषु प्रभुः पायान्द्रसिंहोऽसुरयूथपारिः। विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्यपतश्च गर्भाः। रक्षत्वसौमाध्वनियज्ञकल्पः स्वदष्ट्रयोन्नीतधरो वराहः। रामोद्रिकूटे स्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादात् नारायणः पातु नरश्च हासात्। दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात्। सनत्कुमारो वतु कामदेवा त्ययशीर्षा मां पथि देवहेलनात्। देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात्। धन्वन्तरिर्भगवान् पात्तु पथ्याद् द्वन्द्वाद्भ्रयादृशभो निर्जितात्मा। यज्ञश्च लोकादवताञ्चनान्ताद् बलो गणात् क्रोधवशां दहीन्द्रः। द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात्। कल्किः कलेः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः। मां केशवो गदया प्रातरव्याद् गोविन्द आसङ्गमवात्तवेणुः। नारायणः प्राहण उदात्तशक्तिर मध्यं दिने विष्णुररीन्द्रपाणिः। देवोपराहने मधुहोग्रधन्वां सायं त्रिधामावतु माधवो मां। दोषे हृषीकेश उतार्धरात्रे निषेध एकोवत पद्मनाभः। श्रीवत्सधामा पररात्र ईशः प्रत्योष ईशोऽसि धरो जनार्दनः। दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः। चक्रमयुगान्ता नलतिग्मनेमि प्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्धिदन्दग्धरिषैन्यमाशु कक्षं यथा वात सखो हुताशः। गदेश निस्पर्श निविस्फुलिङ्गे निष्पिण्ढि निष्पिण्ढ्यजितप्रियासी कूष्माण्डवैनायक यक्षरक्षो
भूतग्रहाश्चूर्णय चूर्णयारीन् त्वमया तु धान प्रमथ प्रेतमात्री पिशाच विप्रग्रह घोर दृष्टीन् दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरैर्हृदयानि कंपयन् त्वम तिग्मधारा शिवरारि सैन्यं मेष प्रयुक्तो मम छिन्धि छिन्धि चक्षुषि चरम छत चंद्र छादै जुषामघोनां हर पाप चक्षुषां यन्नो भयं गृहेभ्यो भूतकेतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान्नाम रूपास्त्रकीर्तनात् प्रयान्तो सक्षयं सद्यो येन ह्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथेकात्म्यानुभावानां विकल्पारहितः स्वयं भूषणायुधलिङ्गाख्यां तत्ते शक्तिः स्वमाययां तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वहे स्वरूपेर्णः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमदः समन्ता दन्तर्बहिर्भगवान् नारसिंहः प्रहापयं लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः भगवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य सञ्जसायेन दंशितोऽसुरयूथपान् एतद्धार्यमाणस्तु यमयं पश्यति चक्षुषां पदा वा संस्पृशेत् सद्यः साद्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्योग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्चित इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वाङ्गं जहौ सौमरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्व्रतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः स विमानो ह्यवाक्षिराः सवालखिल्यवचना दस्तिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले योधारयति चाद्रितः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाचतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् यया गुप्तः सहस्राक्षः सवाहान्द्रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महीन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वरम सन्नहेद्भय आगते पादयोर्जानुनोरूर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यां दोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वां करन्यासं ततः कुर्याद् द्वादशाक्षरविद्यया प्रणवादियकारान्त मङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्हृदय ओंकारं विकारमनुमूर्धनी सकारं तो भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्ज्यान् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः
सविसर्गं फडन्तं तत सर्वदिक्षु विनिर्दिशेत्। ओम विष्णवे नमः। आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्यातेजस्तपो मूर्तिमिमं मन्त्रमुदाहरेत्। ओम हरिर्विदध्यान् मम सर्वरक्षां न्यस्तांग्रिपद्महापतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चापां पाशान्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मात्स्यमूर्तिर यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवामनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याज्यमुखादिषु प्रभुः पायान्द्रसिंहोऽसुरयूथपारिहि विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्यपतश्च गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पः स्वदष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वत विप्रवासे सलक्ष्मणौ व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादात् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवा त्ययशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्तु पथ्याद् द्वन्द्वाद्भ्रयादृशभो निर्जितात्मा यज्ञश्च लोकादवताञ्चनान्तात् बलोगणात्क्रोधवशां दहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कल्किः कलेः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्द आसङ्गमवात्तवेणुः नारायणः प्राहण उदात्तशक्तिर् मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराहने मधुहोग्रधन्वां सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निषेध एकोवत पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्योष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि प्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धरिषैन्यमाशु कक्षं यथावात सखो हुताशः गदेश निस्पर्श निविस्फुलिङ्गे निष्पिण्ढि निष्पिण्ढ्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णयचूर्णयारीन् त्वमयातु धानप्रमथप्रेतमात्री पिशाच विप्रग्रहघोरदृष्टीन् दरेन्द्रविद्रावयकृष्णपूरितो भीमस्वनोरैर्हृदयानि कम्पयन् त्वमतिग्मधारा शिवरारिसैन्यं मेषप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चरमच्छतचन्द्रच्छादै द्विषामघोनां हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूत्केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान्नामरूपास्त्रकीर्तनात् प्रयान्तु सक्षयं सद्यो येन ह श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा कि भगवानेव वस्तुतः सदसच्चयत सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्पारहितः स्वयं भूषणायुधलिङ्गाख्या तत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वहे स्वरूपेर्णः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमदः समन्ता दन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः भगवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य सञ्जसायेन दंशितोऽसुरयूथपान्।
एतद्धार्यमाणस्तु यम यम पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साद्वसात् स विमुच्यते न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत् राजदस्योग्रहादिभ्य व्याघ्रादिभ्यश्च कर्यचित् इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वांगं जहौ सौमरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर् उरतो यत्र द्विजक्षयः गगनान्यपतत् सद्यः स विमानो ह्यवाक्षिराः सवालखिल्यवचना दस्तिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले योधारयति चाद्रितः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाचतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् यया गुप्तः सहस्राक्षः सवाहान् नृपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महीन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहेकमनः शृणु विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वरम सन्नहेद्भय आगते पादयोर्जानुनोरूर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या दोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद् द्वादशाक्षरविद्यया प्रणवादियकारान्त मङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्हृदय ओंकारं विकारमनुमूर्धनि सकारं तो भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्ज्यान् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे नमः आत्मानं परमं ध्यायेद्धेयं षड्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान् मम सर्वरक्ष्यां न्यस्ताङ्घ्रिपद्महापतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चापां पाशां दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मात्स्यमूर्तिर् यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवामनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान्द्रसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्यपतश्च गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पः स्वदष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वथविप्रवासे सलक्ष्मणौ व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादात् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवा त्ययशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्तुपथ्याद् द्वन्द्वाद्भ्रयादृशभो निर्जितात्मा यज्ञश्च लोकादवताञ्चनान्ताद् बलो गणात् क्रोधवशां दहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कल्किः कलेः कालमलात् प्रपातु
धर्मावनायोरु कृतावतारः माम केशवो गदया प्रातरव्याद् गोविंद आसंगमवात्तवेणुः नारायणः प्राण उदात्त शक्तिर मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराहने मधुहोग्रधन्वां सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निषेध एकोवत पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्योष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनु संध्यं प्रभाते विश्वेश्वरो भगवान कालमूर्तिः चक्रम युगान्तानलतिग्मनेमि प्रमत्समन्ताद् भगवत् प्रयुक्तं दन्दग्धि दन्दग्ध्य ऋषैन्यमाशु कक्षं यथावात् सखो हुताशः गदेश निस्पर्श निविस्फुलिङ्गे निष्पिण्ड निष्पिण्ड्यजित प्रियासि कूष्माण्डवैनायक यक्ष रक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वमयातु धाना प्रमथ प्रेतमात्री पिशाच विप्रग्रह घोर दृष्टीन् दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वम तिग्मधारा शिवरारि सैन्यं मेष प्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चरमच्छत चन्द्रच्छादै द्विषामघोनां हर पाप चक्षुषां यन्नो भयं गृहेभ्यो भूतकेतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान्नाम रूपास्त्रकीर्तनात् प्रयान्तु सक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या तत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वहे स्वरूपेर्णः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमदः समन्ता दन्तर्बहिर्भगवान् नारसिंहः प्रहापयं लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः भगवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य सञ्जसा येन दंशितोऽसुरयूथपान् एतद्धार्यमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साद्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्योग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्यचित् इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वाङ्गं जहौ सौमरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्व्रतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः स विमानो ह्यवाक्षिराः सवालखिल्यवचना दस्तिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चाद्रितः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाचतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृदे सुरान् यया गुप्तः सहस्राक्षः सवाहान् नृपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महीन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहेकमनः शृणु विश्वरूप उवाच
धौताङ्घ्रिपाणिराचम्य सपवित्र उदं मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वरम सन्नहेद्भय आगते पादयोर्जानुनोरूर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यां दोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वां करन्यासं ततः कुर्याद् द्वादशाक्षरविद्यया प्रणवादियकारान्त मङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्हृदय ओंकारं विकारमनुमूर्धनीं सकारं तो भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्ज्यान् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे नमः आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्महापतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चापां पाशां दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मात्स्यमूर्तिर् यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवामनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान्द्रसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्यपतश्च गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पः स्वदष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात्प्रमादात् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवा जयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्तु पथ्याद् द्वन्द्वाद्भ्रयादृशभो निर्जितात्मा यज्ञश्च लोकादवताञ्चनान्ताद् बलो गणात् क्रोधवशां दहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कल्किः कलेः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्द आसङ्गमवात्तवेणुः नारायणः प्राहण उदात्तशक्तिर् मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वां सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निषेथ एकोवत पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्योष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रमयुगान्तानलतिग्मनेमि प्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिषैन्यमाशु कक्षं यथावात् सखो हुताशः गदेशनिस्पर्शनिविस्फुलिङ्गे निष्पिण्ढिनिष्पिण्ढ्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णयचूर्णयारीन् त्वमयातु धानप्रमथप्रेतमात्री पिशाच विप्रग्रहघोरदृष्टीन् दरेन्द्रविद्रावयकृष्णपूरितो भीमस्वनोरैर्हृदयानि कम्पयन् त्वमतिग्मधारा शिवरारिसैन्यं मेषप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चरमच्छतचन्द्रच्छादै द्विषामघोनां हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूत्केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान्नामरूपास्त्रकीर्तनात् प्रयान्तु सक्षयं सद्यो येन ह्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः
सर्वापद्भ्यो हरेर्नाम रूपयाना युधानि नः बुद्धीन्द्रिय मनः प्राणान् पान्तु पार्षद भूषणाः यथा कि भगवानेव वस्तुतः सदसच्चयत सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथेकात्म्यानुभावानां विकल्पारहितः स्वयं भूषणायुधलिङ्गाख्या तत्ते शक्तिः स्वमायया तेनेव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वहे स्वरूपेर्णः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमदः समन्ता दन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः भगवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य सञ्जसायेन दंशितोऽसुरयूथपान् एतद्धार्यमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्योग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्यचित् इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वाङ्गं जहौ सौमरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्व्रतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः स विमानो ह्यवाक्षिराः सवालखिल्यवचना दस्तिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले योधारयति चाद्रितः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाचतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् यया गुप्तः सहस्राक्षः सवाहान्द्रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महीन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहेकमनः शृणु विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वरम सन्नहेद्भय आगते पादयोर्जानुनोरूर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यां दोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद् द्वादशाक्षरविद्यया प्रणवादियकारान्त मङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्हृदय ओंकारं विकारमनुमूर्धनी सकारं तो भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्ज्यान् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे नमः आत्मानं परमं ध्यायेद्धेयं षड्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्महापतकेन्द्रपृष्ठे दरारिचरमासि गदेषु चापां पाशां दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मात्स्यमूर्तिर् यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवामनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजमुखादिषु प्रभुः पायान्द्रसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्यपतश्च गर्भाः
रक्षत्व सौमाध्वनि यज्ञ कल्पः स्वदश्रयोन्नीत धरो वराहः रामोद्रिकूटे स्वत विप्रवासे सलक्ष्मणो व्याद भरताग्रजोस्मान् मामुग्रधर्मादखिलात् प्रमादात् नारायणः पातु नरश्चहासात् दत्तस्त्वयोगादथ योगनाथः पायाद् गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवा त्ययशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्तु पथ्याद् द्वन्द्वाद्भ्रयादृशभो निर्जितात्मा यज्ञश्च लोकादवताञ्चनान्ताद् बलोगणात् क्रोधवशां दहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कल्किः कलेः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्द आसङ्गमवात्तवेणुः नारायणः प्राहण उदात्तशक्तिर् मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वां सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निषेध एको वत पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्योष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनु सन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रमयुगान्ता नलतिग्मनेमि प्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिषैन्यमाशु कक्षं यथा वात सखो हुताशः गदेश निस्पर्श निविस्फुलिङ्गे निष्पिण्ढि निष्पिण्ढ्यजितप्रियासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहाश्चूर्णयचूर्णयारीन् त्वमयातु धाना प्रमथ प्रेतमात्री पिशाच विप्रग्रहघोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरैर्हृदयानि कम्पयन् त्वम तिग्मधारा शिवरारिसैन्यं मेषप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चरमच्छतचन्द्रच्छादै द्विषामघोनां हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूत्केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान्नामरूपास्त्रकीर्तनात् प्रयान्तु सक्षयं सद्यो येन ह्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्पारहितः स्वयं भूषणायुधलिङ्गाख्यां तत्ते शक्तिः स्वमाययां तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वहे स्वरूपेर्णः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमदः समन्ता दन्तर्बहिर्भगवान् नारसिंहः प्रहापयं लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः भगवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य सञ्जसायेन दंशितोऽसुरयूथपान् एतद्धार्यमाणस्तु यमयं पश्यति चक्षुषां पदा वा संस्पृशेत् सद्यः साद्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्योग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्यचित् इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वाङ्गं जहौ सौमरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्व्रतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः स विमानो ह्यवाक्षिराः सवालखिल्यवचना दस्तिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां
स्नात्वा धाम समन्वगात्। श्री शुक उवाच य इदं शृणुयात् काले योधारयति चाद्रितः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। एतां विद्यामधिगतो विश्वरूपाचतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्। यया गुप्तः सहस्राक्षः सवाहान्द्रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महीन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वरम सन्नहेद्भय आगते पादयोर्जानुनोरूर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यां दोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वां करन्यासं ततः कुर्याद् द्वादशाक्षरविद्यया प्रणवादियकारां तं मङ्गुल्यङ्गुष्ठपर्वसूं न्यसेद्हृदय ओंकारं विकारमनुमूर्धनीं सकारं तो भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्ज्यान् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे नमः। आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्महापतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चापां पाशां दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मात्स्यमूर्तिर यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवामनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान्द्रसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्यपतश्च गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पः स्वदष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वत विप्रवासे सलक्ष्मणौ व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादात् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवा तयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्तु पथ्याद् द्वन्द्वाद्भ्रयादृशभो निर्जितात्मा यज्ञश्च लोकादवताञ्चनान्तात् बलो गणात् क्रोधवशां दहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कल्किः कलेः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्द आसङ्गमवात्तवेणुः नारायणः प्राहण उदात्तशक्तिर् मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वां सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निषेध एकोवत् पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्योष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि प्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिषैन्यमाशु कक्षं यथावात् सखो हुताशः
गदेश निस्पर्श निविस्फुलिंगे निस्पिंड निस्पिंडजित प्रियासी कूष्मांडवैनायक यक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वमयातु धान प्रमथ प्रेतमात्री पिशाच विप्रग्रह घोर दृष्टीन् दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरैर्हृदयानि कंपयन् त्वमतिग्मधारा शिवरारि सैन्यम् मेष प्रयुक्तो मम छिन्धि छिन्धि चक्षुषि चरम छत चंद्र छादै जुषाम घोनाम हर पाप चक्षुषाम यन्नो भयं गृहेभ्यो भूतकेतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान्नाम रूपास्त्रकीर्तनात् प्रयान्तु सक्षयं सद्यो येन ह्रेयः प्रतीपकाः गरुडो भगवान स्तोत्रस्तोभश्छन्दोमय प्रभु रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा कि भगवानेव वस्तुतः सदसच्चयत सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथेकात्म्यानुभावानां विकलपारहितः स्वयं भूषणायुधलिङ्गाख्या तत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वहे स्वरूपेर्णः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमदः समन्ता दन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः भगवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य सञ्जसायेन दंशितोऽसुरयूथपान् एतद्धार्यमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्योग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्चित इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वाङ्गं जहौ सौमरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्व्रतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः स विमानो ह्यवाक्षिराः सवालखिल्यवचना दस्तिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चाद्रितः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाचतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् यया गुप्तः सहस्राक्षः सवाहान्द्रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महीन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहेकमनः शृणु विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वरम सन्नहेद्भय आगते पादयोर्जानुनोरूर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या दोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद् द्वादशाक्षरविद्यया प्रणवादियकारान्त मङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्हृदय ओंकारं विकारमनुमूर्धनीं सकारं तो भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्ज्यान्
नकारं सर्वसंधिषु मकारमस्त्रमुद्दिश्य मंत्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत सर्वदिक्षु विनिर्दिशेत्। ओम विष्णवे नमः। आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मंत्रमुदाहरेत्। ओम हरिर्विदध्यान् मम सर्वरक्षां न्यस्तांग्रिपद्महापतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चापां पाशां दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मात्स्यमूर्तिर यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवामनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान्द्रसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्यपतश्च गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पः स्वदश्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वत विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात्प्रमादात् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवा त्ययशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्तु पथ्यात् द्वन्द्वाद्भ्रयादृशभो निर्जितात्मा यज्ञश्च लोकादवताञ्चनान्तात् बलोगणात् क्रोधवशां दहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कल्किः कलेः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्द आसङ्गमवात्तवेणुः नारायणः प्राण उदात्तशक्तिर् मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निषेथ एकोवत पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्योष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रमयुगान्तानलतिग्मनेमि प्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिषैन्यमाशु कक्षं यथावात् सखो हुताशः गदेश निःस्पर्श निविस्फुलिङ्गे निष्पिण्ढि निष्पिण्ढ्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णयचूर्णयारीन् त्वमयातु धाना प्रमथ प्रेतमात्री पिशाच विप्रग्रहघोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरैर्हृदयानि कम्पयन् त्वम तिग्मधारा शिवरारिसैन्यं मेषप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चरमच्छतचन्द्रच्छादै द्विषामघोनां हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूत्केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान्नामरूपास्त्रकीर्तनात् प्रयान्तु सक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्पारहितः स्वयं भूषणायुधलिङ्गाख्या तत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्णः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमदः समन्ता दन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः
भगवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्यसञ्जसायेनं दंशितोऽसुरयूथपान् एतद्धार्यमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्योग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्यचित् इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वाङ्गं जहौ सौमरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्व्रतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः स विमानो ह्यवाक्षिराः सवालखिल्यवचना दस्तिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले योधारयति चाद्रितः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाचतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् यया गुप्तः सहस्राक्षः सवाहान्द्रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महीन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वरम सन्नहेद्भय आगते पादयोर्जानुनोरूर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यां दोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद् द्वादशाक्षरविद्यया प्रणवादियकारान्त मङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्हृदय ओंकारं विकारमनुमूर्धनीं सकारं तो भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्ज्यान् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे नमः आत्मानं परमं ध्यायेद्धेयं षड्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपदमहापतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चापां पाशां दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मात्स्यमूर्तिर् यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवामनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याज्यमुखादिषु प्रभुः पायान्द्रसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्यपतश्च गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पः स्वदष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वथ विप्रवासे सलक्ष्मणौ व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादात् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारौ वतु कामदेवा त्ययशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्तु पथ्याद् द्वन्द्वाद्भ्रयादृशभो निर्जितात्मां यज्ञश्च लोकादवताञ्चनान्ताद् बलोगणात् क्रोधवशां दहीन्द्रः
द्वैपायनो भगवान प्रबोधात् बुद्धस्तु पाखंड गण प्रमादात् कल्किः कलेः कालमलात् प्रपातु धर्मावनायोरु कृतावतारः माम केशवो गदया प्रातरव्याद् गोविंद आसंगमवात्तवेणुः नारायणः प्राण उदात्त शक्तिर मध्यम दिने विष्णुररीन्द्रपाणिः देवोपराहने मधुहोग्रधन्वां सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशेत एको वत पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्योष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनु संध्यं प्रभाते विश्वेश्वरो भगवान कालमूर्तिः चक्रम युगांता नलतिग्मनेमि प्रमत्समन्ताद् भगवत् प्रयुक्तं दंदग्धि दंदग्धि ऋषैन्यमाशु कक्षं यथावात सखो हुताशः गदेश निस्पर्श निविस्फुलिंगे निस्पिंडे निस्पिंडे जित प्रियासी कूष्मांडवैनायक यक्ष रक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वमयातु धान प्रमथ प्रेतमात्री पिशाच विप्रग्रह घोर दृष्टीन् दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरैर्हृदयानि कंपयन् त्वम तिग्मधारा शिवरारि सैन्यं मेष प्रयुक्तो मम छिन्धि छिन्धि चक्षुषि चरम छत चंद्र छादै द्विषामघोनां हर पाप चक्षुषां यन्नो भयं गृहेभ्यो भूतकेतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान्नाम रूपास्त्रकीर्तनात् प्रयान्तु सक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान स्तोत्रस्तोभश्छन्दोमय प्रभु रक्षत्वशेषकृच्छेभ्यो विश्वक्सेन स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्पारहितः स्वयं भूषणायुधलिङ्गाख्या तत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्णः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमदः समन्ता दन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकय भयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः भगवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य सञ्जसायेन दंशितोऽसुरयूथपान् एतद्धार्यमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साद्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्योग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्यचित इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वाङ्गं जहौ सौमरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्व्रतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः सविमानो ह्यवाक्षिराः सवालखिल्यवचना दस्तिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले योधारयति चाद्रितः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाचतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् यया गुप्तः सहस्राक्षः सवाहान्द्रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्मनारायणात्मकं यथा तथायिनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रौ
महीन्द्रायानुपृच्छते नारायणाख्यम वरमाह तदिहेकमनः श्रृणु विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वरम सन्नहेद्भय आगते पादयोर्जानुनोरूर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यां दोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद् द्वादशाक्षरविद्यया प्रणवादियकारान्त मङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्हृदय ओंकारं विकारमनुमूर्धनी सकारं तो भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्ज्यान् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे नमः आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्महापतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चापां पाशां दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मात्स्यमूर्तिर् यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवामनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याज्यमुखादिषु प्रभुः पायान्द्रसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्यपतश्च गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पः स्वदष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वथ विप्रवासे सलक्ष्मणौ व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात्प्रमादात् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवा जयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्तु पथ्याद् द्वन्द्वाद्भ्रयादृशभो निर्जितात्मा यज्ञश्च लोकादवताञ्चनान्ताद् बलो गणात् क्रोधवशां दहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कल्किः कलेः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्द आसङ्गमवात्तवेणुः नारायणः प्राहण उदात्तशक्तिर् मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वां सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निषेध एकोवत पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्योष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रमयुगान्तानलतिग्मनेमि प्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्धिदन्दग्धरिषैन्यमाशु कक्षं यथा वात सखो हुताशः गदेश निस्पर्श निविस्फुलिङ्गे निष्पिण्ढि निष्पिण्ढ्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णयचूर्णयारीन् त्वमयातु धानप्रमथप्रेतमात्री पिशाच विप्रग्रहघोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरैर्हृदयानि कम्पयन् त्वमतिग्मधारा शिवरारिसैन्यं मेषप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चरमच्छतचन्द्रच्छादै द्विषामघोनां हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूत्केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान्नामरूपास्त्रकीर्तनात्
प्रयां तो साक्षयम सद्यो येन हस्रेय प्रतीपका गरुडो भगवान स्तोत्रस्तोभश्छन्दोमय प्रभु रक्षत्वशेषकृच्छेभ्यो विश्वक्सेन स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा कि भगवानेव वस्तुतः सदसच्चयत सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथेकात्म्यानुभावानां विकलपारहितः स्वयं भूषणायुधलिङ्गाख्यां तत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वहे स्वरूपेर्णः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमदः समन्ता दन्तर्बहिर्भगवान् नारसिंहः प्रहापयं लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः भगवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य सञ्जसायेन दंशितोऽसुरयूथपान् एतद्धार्यमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साद्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्योग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्यचित इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वाङ्गं जहौ सौमरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्व्रतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः सविमानो ह्यवाक्षिराः सवालखिल्यवचना दस्तिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले योधारयति चाद्रितः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाचतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् यया गुप्तः सहस्राक्षः सवाहान्द्रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महीन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वरम सन्नहेद्भय आगते पादयोर्जानुनोरूर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यां दोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वां करन्यासं ततः कुर्याद् द्वादशाक्षरविद्यया प्रणवादियकारां तौ मङ्गुल्यङ्गुष्ठपर्वसूं न्यसेद्हृदय ओंकारं विकारमनुमूर्धनीं सकारं तो भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्ज्यान् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे नमः आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान् मम सर्वरक्ष्यां न्यस्ताङ्घ्रिपद्महापतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चापां पाशां दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मात्स्यमूर्तिर् यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवामनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः
दुर्गे षटव्याज मुखादिषु प्रभु पायान्द्र सिंहो सुरयूथ पारिही विमुंचतो यस्य महाट्टहासं दिशो विने दुर्य पतश्च गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पः स्वदष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वत विप्रवासे सलक्ष्मणौ व्याद भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादात् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद् गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवा जयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्तु पथ्याद् द्वन्द्वाद्भ्रयादृशभो निर्जितात्मा यज्ञश्च लोकादवताञ्चनान्ताद् बलोगणात् क्रोधवशां दहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तुपाखण्डगणप्रमादात् कल्किः कलेः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्द आसङ्गमवात्तवेणुः नारायणः प्राहण उदात्तशक्तिर् मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराहने मधुहोग्रधन्वां सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निषेथ एकोवत पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्योष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रमयुगान्तानलतिग्मनेमि प्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिषैन्यमाशु कक्षं यथावात् सखो हुताशः गदेश निस्पर्श निविस्फुलिङ्गे निष्पिण्ढि निष्पिण्ढ्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णयचूर्णयारीन् त्वमयातु धाना प्रमथप्रेतमात्री पिशाच विप्रग्रहघोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरैर्हृदयानि कम्पयन् त्वमतिग्मधारा शिवरारिसैन्यं मेषप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चरमच्छतचन्द्रच्छादै द्विषामघोनां हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूत्केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान्नामरूपास्त्रकीर्तनात् प्रयान्तु सक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा कि भगवानेव वस्तुतः सदसच्चयत सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्पारहितः स्वयं भूषणायुधलिङ्गाख्या तत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वहे स्वरूपेर्णः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमदः समन्ता दन्तर्बहिर्भगवान् नारसिंहः प्रहापयं लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः भगवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य सञ्जसायेन दंशितोऽसुरयूथपान् एतद्धार्यमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साद्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्योग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वाङ्गं जहौ सौमरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्व्रतो यत्र द्विजक्षयः
गगनान्यपतत्सद्यः सविमानो यवाक्षिराः सवालखिल्यवचना दस्तिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले योधारयति चाद्रितः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाचतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् यया गुप्तः सहस्राक्षः सवाहान् नृपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महीन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वरम सन्नहेद्भय आगते पादयोर्जानुनोरूर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या दोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद् द्वादशाक्षरविद्यया प्रणवादियकारान्त मङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्हृदय ओंकारं विकारमनुमूर्धनीं सकारं तो भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्ज्यान् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे नमः आत्मानं परमं ध्यायेद्धेयं षड्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान् मम सर्वरक्ष्यां न्यस्ताङ्घ्रिपद्महापतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चापां पाशां दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मात्स्यमूर्तिर यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवामनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान्द्रसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्यपतश्च गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पः स्वदष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वथविप्रवासे सलक्ष्मणौ व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात्प्रमादात् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवा त्ययशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्तु पथ्याद् द्वन्द्वाद्भ्रयादृशभो निर्जितात्मा यज्ञश्च लोकादवताञ्चनान्ताद् बलो गणात् क्रोधवशां दहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कल्किः कलेः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्द आसङ्गमवात्तवेणुः नारायणः प्राहण उदात्तशक्तिर् मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वां सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निषेथ एकोवत पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्योष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः
चक्रम युगांता नलतिग्मनेमी प्रमत्समंताद भगवत प्रयुक्तं दंदग्धि दंदग्धि ऋषेण्यमाशु कक्षं यथावात सखो हुताशः गदेश निस्पर्श निविस्फुलिंगे निस्पिंड निस्पिंड जित प्रियासी कूष्मांडवैनायक यक्ष रक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वमयातु धाना प्रमथ प्रेतमात्री पिशाच विप्रग्रह घोर दृष्टीन् दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कंपयन् त्वम तिग्मधारा शिवरारि सैन्यम् मेष प्रयुक्तो मम छिन्धि छिन्धि चक्षुषि चरम छत चंद्र छादै जुषामघोनां हर पाप चक्षुषां यन्नो भयं गृहेभ्यो भूतकेतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान्नाम रूपास्त्रकीर्तनात् प्रयान्तु सक्षयं सद्यो येन ह्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्पारहितः स्वयं भूषणायुधलिङ्गाख्या तत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमदः समन्ता दन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः भगवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य सञ्जसा येन दंशितोऽसुरयूथपान् एतद्धार्यमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्योग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्यचित इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वाङ्गं जहौ सौमरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्व्रतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः स विमानो ह्यवाक्षिराः सवालखिल्यवचना दस्तिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले योधारयति चाद्रितः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाचतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्।